श्रीपीताम्बरा बगलामुखी खड्गमाला मन्त्रः। ध्यानम् मध्ये सुधाब्धिमणिमण्डितरत्नवेद्याम् सिंहासनोपरिगतां परिपीतवस्त्रां भ्राम्याद्गदां करनिपीडितवैरिजिह्वां पीताम्बरां कनकमाल्यवतीं नमामि। ॐ ह्लीं सर्वनिन्दकानां सर्वदुष्टानां वाचं स्तम्भय स्तम्भय बुद्धिं विनाशय विनाशय अपरबुद्धिं कुरु कुरु अपस्मारं कुरु कुरु आत्मविरोधीनां शिरोललाटमुखनेत्रकर्णनासिका दन्तोष्ठजिह्वा तालुकण्ठ बाहूदरकुक्षि नाभि पार्श्वद्वय गुह्य गुदाण्ड त्रिकजानुपाद सर्वाङ्गेषु पादादिकेशपर्यन्तम् केशादिपादपर्यन्तम् स्तम्भय स्तम्भय मारय मारय परमन्त्र परयन्त्र परतन्त्राणि छेदय छेदय आत्ममन्त्रयन्त्रतन्त्राणि रक्ष रक्ष सर्वग्रहान् निवारय निवारय सर्वम् अवधिं विनाशय विनाशय दुःखं हन हन दारिद्र्यं निवारय निवारय सर्वमन्त्रस्वरूपिणी सर्वशल्ययोगस्वरूपिणी दुष्टग्रह चण्डग्रह भूतग्रहाकाशग्रह चौरग्रह पाषाणग्रह चाण्डालग्रह यक्षगन्धर्वकिन्नरग्रह ब्रह्मराक्षसग्रह भूतप्रेतपिशाचादीनां शाकिनी डाकिनी ग्रहाणां पूर्वदिशं बन्धय बन्धय वाराही बगलामुखी मां रक्ष रक्ष दक्षिणदिशं बन्धय बन्धय किरातवाराही मां रक्ष रक्ष पश्चिमदिशं बन्धय बन्धय स्वप्नवाराही मां रक्ष रक्ष उत्तरदिशं बन्धय बन्धय धूम्रवाराही मां रक्ष रक्ष सर्वदिशो बन्धय बन्धय कुक्कुटवाराही मां रक्ष रक्ष अधरदिशं बन्धय बन्धय परमेश्वरी मां रक्ष रक्ष सर्वरोगान् विनाशय विनाशय सर्वशत्रुपलायनाय सर्वशत्रुकुलं मूलतो नाशय नाशय शत्रूणां राज्यवश्यं स्त्रीवश्यं जनवश्यं दह दह पच पच सकललोकस्तम्भिनि सकललोकस्तम्भिनि शत्रून् स्तम्भय स्तम्भय स्तम्भनमोहनाकर्षणाय सर्वरिपूणाम् उच्चाटनम् कुरु कुरु। ॐ ह्लीं क्लीं ऐं वाक्प्रदानाय क्लीं जगत्त्रयवशीकरणाय सौं सर्वमनक्षोभणाय श्रीमहासम्पत्प्रदानाय ग्लौं सकलभूमण्डलाधिपत्यप्रदानाय दां चिरञ्जीवने ह्रां ह्रीं ह्रूं क्लां क्लीं क्लूं सौः ॐ ह्रीं बगलामुखे सर्वदुष्टानां वाचं मुखं पदं स्तम्भय जिह्वां कीलय बुद्धिं विनाशय राजस्तम्भिनि क्रों क्रों श्रीं श्रीं सर्वजनसम्मोहिनि सभास्तम्भिनि स्त्रां स्त्रीं सर्वमुखरञ्जिनि मुखं बन्धय बन्धय ज्वल ज्वल हंस हंस राजहंस प्रतिलोम इहलोक परलोक परद्वार राजद्वार। क्लीं क्लूं ह्रीं रूं क्रों क्लीं खानि खानि जिह्वां बन्धयामि। सकलजन सर्वेन्द्रियाणि बन्धयामि। नागस्वमृगसर्प विहङ्गम वृश्चिकादि महोग्रभूतजातं बन्धयामि बन्धयामि। लक्ष्मीं प्रददामि प्रददामि। त्वम् इह आगच्छ आगच्छ अत्रैव निवासं कुरु कुरु। ॐ ह्रीं बगले परमेश्वरि हों फट् स्वाहा। मूलमन्त्रवता कुर्यात् विद्यां न दर्शयेत् क्वचित् विपत्तौ स्वप्नकाले च विद्यां स्तम्भिनीं दर्शयेत्। गोपनीयं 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 प्रयत्नतः प्रकाशनात् सिद्धिहानिः स्याद्वश्यं मरणं भवेत्। दद्यात् शान्ताय शान्ताय कौलाचारपरायणः दुर्गा भक्ताय शैवाय मृत्युञ्जय रताय च तस्मै दद्यात् इमं खड्गं स शिवो नात्र संशयः।